भगवान शिव का यह अत्यंत चमत्कारी मंत्र आपके जीवन में समृद्धि का ऐसा द्वार खोलेगा कि यह मंत्र बजाते ही आपके घर में धन की गंगा बहने लगेगी भक्तों। क्योंकि प्राचीन आध्यात्मिक संहिताओं और शिव पुराण के अनुसार महादेव ही दारिद्र्य दहन स्तोत्र के स्वामी हैं, जो अपने भक्त की गरीबी को क्षण भर में भस्म करने की शक्ति रखते हैं। इसलिए शास्त्रों में उन्हें रजत प्रकाशन कहा गया है, यानी चांदी जैसी शुभ्र कांति वाले प्रभु जो अपने भक्तों को पलक झपकते ही विपुल धन और राशि प्रदान करते हैं। आज हम उसी महाशक्तिशाली शिव मंत्र का पाठ करेंगे जो आपके सदन में धन की अविरल धारा प्रवाहित करने और अगाध स्वर्ण संपदा लाने का सामर्थ्य रखता है। भक्तों, यह मंत्र आपके प्रारब्ध की हर आर्थिक बाधा को महादेव के अमोघ तेज से विदारित कर देता है और कुबेर के प्रिय कैलाशपति की कृपा से आपके कोष यानी तिजोरी को अचंचल रूप से भर देता है। इस दिव्य मंत्र के प्रभाव से दरिद्रता की हर ग्रंथि भस्म हो जाती है और उमाकांत की करुणा दृष्टि आपके भवन में अक्षय लक्ष्मी के रूप में स्थापित हो जाती है, जिससे धन दौलत गंगा जैसी आपके घर और जीवन में बहने लगती है। अगर आप भी भगवान शिव के इस शक्ति का लाभ जीवन भर लेना चाहते हैं तो आप सच्चाई के मार्ग पर चलते हुए नियम के अनुसार 108 दिन तक रोज एक माला जाप यानी संख्या के अनुसार पूरा 108 बार इस मंत्र पाठ को श्रवण करें। पहले ही दिन से भगवान शिव की कृपा आपको प्राप्त होने लगेगी। भक्तों, सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यच्छति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय। मम सदने धनधाराम् अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थितां सकल आर्थिक बाधाम् अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदां मम कोशे अचंचलं पूरय पूरय। सकल दारिद्र्य ग्रंथिं भस्मसात् कुरु कुरु। ऐश्वर्यं दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षं मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यच्छति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय। मम सदने धनधाराम् अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थितां सकल आर्थिक बाधाम् अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदां मम कोशे अचंचलं पूरय पूरय। सकल दारिद्र्य ग्रंथिं भस्मसात् कुरु कुरु। ऐश्वर्यं दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षं मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यच्छति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय। मम सदने धनधाराम् अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थितां सकल आर्थिक बाधाम् अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदां मम कोशे अचंचलं पूरय पूरय। सकल दारिद्र्य ग्रंथिं भस्मसात् कुरु कुरु। ऐश्वर्यं दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षं मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यच्छति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ। ह्रीं हरं नमः शिवाय। मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते अस्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय। मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते अस्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय। मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते अस्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय। मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते अस्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय। मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं ह्रौं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं ह्रौं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं ह्रौं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं ह्रौं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं ह्रौं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलास पतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्म सात कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलास पतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्म सात कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलास पतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्म सात कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलास पतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्म सात कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलास पतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्म सात कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुख दहनम रजत प्रकाशम भक्तेष्टदायक विभुं वरदम प्रसन्नम यक्षति राशि विपुलम निमेषात् सुभक्ते स्तौति त्रिलोचन विभुम शुभ संपदम तम। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु। मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय। कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय। सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु। ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय। उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय। महावैभव प्रदाय स्वाहा। दारिद्र्य दुःखदहनं रजत प्रकाशं भक्तेष्टदायक विभुं वरदं प्रसन्नं यक्षति राशि विपुलं निमेषात् सुभक्ते स्तौति त्रिलोचन विभुं शुभ संपदं तम्। ॐ ह्रीं हरं नमः शिवाय मम सदने धनधाराम अविरल गत्या प्रवाहितं कुरु कुरु मम प्रारब्धे स्थिताम सकल आर्थिक बाधाम अमोघ तेजसा विदारय विदारय कैलासपतये कुबेर प्रियाय अगाध स्वर्ण संपदाम मम कोशे अचंचलम पूरय पूरय सकल दारिद्र्य ग्रंथिम भस्मसात् कुरु कुरु ऐश्वर्यम दिव्य शक्तिभिः वर्धय वर्धय उमाकांत करुणा कटाक्षम मम भवने अक्षय लक्ष्मी रूपेण स्थापय स्थापय महावैभव प्रदाय स्वाहा। यदि आप भी चाहते हैं कि महादेव की कृपा से आपके घर में धन की गंगा बहे और सारी आर्थिक बाधाएं दूर हों, तो अपने स्वभाव में विनम्रता और कर्म में ईमानदारी रखें और नित्य इस मंत्र पाठ को एक बार पूरा सुनें। वीडियो को लाइक शेयर करें और यदि आप इस दरबार में पहली बार पधारे हैं तो चैनल को सब्सक्राइब कर दरबार की घंटी जरूर बजाएं। धैर्य रखें, त्रिलोचन विभु का आशीर्वाद आपके ऊपर सदैव बनी रहेगी भक्तों।